ॐ श्री गणेशाय नमः। अथ श्री सूर्यकवच। श्री सूर्य उवाच। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं सांब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके। तव। तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचनागुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते। तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य संकीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते। तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन। यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनम्। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं। त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु। श्रीसूर्य उवाच। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यद्ज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानाम् अधिपो भवत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवम् इन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु भालकम्। सूर्योऽव्यानयनद्वन्द्वम् आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विशद् आद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठेन्नित्यं रोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं क्षमाः। दूरादेव पलायन्ते तस्य सङ्कीर्णतादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमैः। रविवारे च सङ्क्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायाम् अथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्यदेवार्पणमस्तु।